दशकम् 18 श्लोकास् 4, 5 and 6 तन्नाशात् खलजन भीरुकैर्मुनीन्द्रैः स्था बदलु मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे मथिता दयोरु दण्डात् दोर्दण्डे परिमथिते त्वमा विरासीः तन्नाशात् कलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दयोरुदण्डात् दोर्दण्डे परिमथिते त्वमा विरासीः विख्यातः पृथुरिति ताप सोपदिष्टैः सूताद्यै देगे यावत्तु ऐकार सूताद्यैः परिणुत भावि भूरि वीर्यः वेनार्त्या कबलित संपदं धरित्रीः मा बदलु इकड़े धरित्रीः अंत केळगडे आक्रांतां निज धनुषा समामकार्षीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुत भावि भूरि वीर्यः वेनार्त्या कबलित संपदं धरित्रीः आक्रांतां निजधनुषा समामकार्षीः भूयस्तां निजकुल मुख्य वत्सयुक्तैः अर्कावत्तु बदलु युक्तैः देवाद्यै समुचित चारु भाजनेषु अन्नादीनभिलषितानि यानि तानि स्वच्छन्दं सुरभि तनु मदूदुहस्त्वं भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीनभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मदूदुहस्त्वं तन्नाशात् कलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दयोरुदण्डात् दोर्दण्डे परिमथिते त्वमा विरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यै परिणुत भावि भूरि वीर्यः वेनार्त्या कबलित संपदं धरित्रीः आक्रांतां निजधनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीनभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मदूदुहस्त्वम्।